श्री गणेशाय नमः। अथ श्री बृहस्पति कवच विनियोगः। ॐ अस्य श्री बृहस्पति कवचस्तोत्रमन्त्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः गुरुर्देवता गं बीजं श्रीशक्तिः क्लीं कीलकं गुरुप्रीत्यर्थं जपे विनियोगः। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः, जिह्वां पातु सुराचार्यो नासां मे वेदपारगः, मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः, भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः, स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः, नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः, कटिं पातु जगद्वन्द्य ऊरु मे पातु वाक्पतिः, जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा, अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः, जिह्वां पातु सुराचार्यो नासां मे वेदपारगः, मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः, भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः, स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः, नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः, कटिं पातु जगद्वन्द्य ऊरु मे पातु वाक्पतिः, जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा, अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः, जिह्वां पातु सुराचार्यो नासां मे वेदपारगः, मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः, भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः, स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः, नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः, कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः। कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कण्ठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्य ऊरू मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः। सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री बृहस्पति देवार्पणमस्तु।